अस्य श्री तुलसीकवचस्तोत्रमन्त्रस्य श्रीमहादेवऋषिः अनुष्टुप्छन्दः श्रीतुलसीदेवता मम ईप्सितकामनासिद्ध्यर्थे जपे विनियोगः। तुलसी श्रीमहादेवी नमः पंकजधारिणी शिरो मे तुलसी पातु फालं पातु यशस्विनी। ఒకటి दृशौ मे पद्मनयना श्रीसखी श्रवणे मम घ्राणं पातु सुगन्धामि मुखं च सुमुखी मम। రెండు जिह्वां मे पातु शुभदा कण्ठं विद्यामयी मम स्कन्धौ कल्हारिणी पातु हृदयं विष्णुवल्लभा। మూడు पुण्यदा मे पातु मध्यं नाभिं सौभाग्यदायिनी कटिं कुण्डलिनी पातु ऊरू नारदवन्दिता। నాలుగు जननी जानुनी पातु जङ्घे सकलवन्दिता नारायण प्रिया पादौ सर्वाङ्गं सर्वरक्षिणी। ఐదు संकटी विषमी दुर्गे भयी वादी महाहवे नित्यं हि सन्ध्ययोः पातु तुलसी सर्वतः सदा। ఆరు इतीदं परमं गुह्यं तुलस्याः कवचामृतं मर्त्यानाममृतार्धाय भीतानामभयाय च। ఏడు मोक्षाय च मुमुक्षूणां ध्यायिनां ध्यानयोगकृत् वशाय वश्यकामानां विद्यायै वेदवादिनाम्। ఎనిమిది द्रविणाय दरिद्राणां पापिनां पापशान्तये अन्नाय क्षुधितानां च स्वर्गाय स्वर्गमिच्छताम्। తొమ్మిది पशव्यं पशुकामानां पुत्रदं पुत्रकाङ्क्षिणां राज्याय भ्रष्टराज्यानाम् अशान्तानां च शान्तये। పది भक्त्यर्थं विष्णुभक्तानां विष्णौ सर्वान्तरात्मनि जाप्यं त्रिवर्गसिद्ध्यर्थं गृहस्थेन विशेषतः। 11 उद्यन्तं चण्डकिरणमुपस्थाय कृताञ्जलिः तुलसी कानने तिष्ठान्नासीनो वा जपेदिदं। 12 सर्वान् कामान् अवाप्नोति तथैव मम सन्निधिं मम प्रियकरं नित्यं हरिभक्तिविवर्धनं। 13 यास्यान्मृतप्रजा नारी तस्या अंगं प्रमार्जयेत् सा पुत्रं लभते दीर्घजीविनं चाप्यरोगिणं। 14 वन्ध्याया मार्जयेदंगं कुशैर्मन्त्रेण साधकः सापि संवत्सरादेव गर्भं धत्ते मनोहरं। 15 अश्वत्थे राजवश्यार्पी जपेदग्ने सुरूपभाक् पलाशमूले विद्यार्पी तेजोर्थ्यभिमुखो रवेहि। 16 कन्यार्पी चण्डिकागेहि शत्रुहत्यै गृही मम श्रीकामो विष्णुगेहि च उद्यानी स्त्रीवशा भवेत्। 17 किमत्र बहुनोक्तेन शृणु सैन्येश तत्त्वतः यं यं काममभिध्यायेत्तं तं प्राप्नोत्यसंशयम्। 18 मम गेहगतस्त्वं तु तारकस्य वधेच्छया जपं स्तोत्रं च कवचं तुलसीगतमानसः। 19 मण्डलात् तारकं हन्ता भविष्यसि न संशयः। 20 इति श्री ब्रह्माण्डपुराणे तुलसीमाहात्म्ये तुलसीकवचं सम्पूर्णम्। ओम शान्तिः शान्तिः शान्तिः।